द्रोहं भिक्षार्थं वै भ्रमे महिं यदि जानासि कृपया कथयो प्रभु। ओम वृद्धब्रह्मण उवाच सत्यनारायणो विष्णुरवाञ्छितार्थफलप्रदः तस्य तं पूजनं विप्र कुरुस्व व्रतमुत्तमं यत् कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्यापि विप्राया भाष्यतः सत्यनारायणो वृद्धस्तत्रैवान्तरधीयत तद्व्रतं संकरिष्यामि यदुक्तं ब्रह्मणैव वै इति संचिते विप्रोऽसो रात्रौ निद्रां न लब्धवान् ततः प्रातः समुत्थाय सत्यनारायण व्रतं करिष्येति संकल्प्य भिक्षार्थगमद्विजः तस्मिन्नेव दिने प्रचुरं द्रव्यमाप्तवान् तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत् सर्वदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव सद्विज श्रेष्ठो व्रतस्यास्य प्रभावतः ततः प्रभृति कालं च मासी मासी व्रतं कृतम्। एवं नारायणस्येदं व्रतं कृत्वा द्विजोत्तमः सर्वपाप विनिर्मुक्तो दुर्लभं मोक्षमाप्तवान्। व्रतमस्य यदा विप्रं पृथिव्यां संकरिष्यति तदैव सर्वदुःखं तु मनुजस्य विनश्यति। एवं नारायणेनोक्तं नारदाय महात्मने मया तत्कृतं विप्राः किमन्यत् कथयामि वः ऋषयः ऊचुः तस्माद् विप्राः श्रुतं केनं पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामः श्रद्धास्माकं प्रजायते। श्रुत उवाच शृणुध्वं मुनयः सर्वव्रतं येन कृतं भुवि एकदा सद्विजवारो यथा विभव विस्तरे बन्धुभिः स्वजने सार्धं व्रतं कर्तुं समुद्यतः एतस्मिन्नन्तरे काले काशक्रेता समागतम्। बहिः काष्ठं च संस्थाप्य विप्रस्य गृहमाय तृष्णया पीडितात्मा च दृष्ट्वा विप्रं कृतं व्रतं प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया कृते किं फलमाप्नोति विस्तराद् वद मे प्रभो। विप्र उवाच सत्यनारायणस्येदं व्रतं सर्वप्सितप्रदं तस्य प्रसादान्मे सर्वं धनधान्यादिकं तस्मादेतद् व्रतं ज्ञात्वा काष्ठक्रेता तेहर्षितः तपोजलं प्रसादं च भूत्वा स नगरमेव सत्यनारायणं देवं मनसा इत्यचिन्तयत् काष्ठविक्रेतो ग्राम्य प्राप्यते चाद्यधनं तेनैव सत्यदेवस्य करिष्ये व्रतमुक्तमम् इति संचिते मनसा काष्ठं धृत्वा तुमस्तके जगाम नगरे रम्य धनिनां यत्र संस्थितिः तदिन्यकाष्ठमूलं च द्विगुणं प्राप्तवान् सो ततः प्रसन्न हृदयः सुपक्वं कदलीफलं शर्कराघृतं दुग्धं च गोधूमस्य चूर्णकं कृत्वा एकत्र सपादं च गृहीत्वा स्वगृहं ययो ततो बन्धून् समाहूय चकार विधिना व्रतं तद्व्रतस्य प्रभावेण धनपुत्रान् वितोऽभवत्। इह लोके सुखं भुक्त्वा चान्ते सत्यपूरमेव इति श्रीस्कन्दपुराणे देवाखण्डे श्री सत्यनारायण कथायां द्वितीयोऽध्यायः। प्रेम से बोलिए वृंदावन बिहारी लाल की जय, श्री सत्यनारायण भगवान की जय। पुनः हाथ में पुष्प और तुलसी दल लेकर के तृतीय अध्याय का श्रवण करना है। अथ तृतीयोऽध्यायः। सूत उवाच पुनरग्रे प्रवक्ष्यामि शृणुध्वं मुनिसत्तमाः। पुराचोल्कामुखो नाम नृपश्चासीन् महामतिः जितेन्द्रियः सत्यवादी ययो देवालयं प्रति दिने दिने धनं दत्त्वा द्विजान् सन्तोषयत्सुरी भार्या तस्य प्रमुग्धा च सरोजवदना सती भद्रशीला नदी तीरे सत्यस्य व्रतमाचरत्। एतस्मिन्नन्तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहुधनेर्णेके परिपूरितः नावं संस्थाप्य तत्तीरे जगाम पतिं प्रति दृष्ट्वा सव्रतिनं भूपापप्रच्छ विनयान्वितः। साधुरुवाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतं। महाराजोवाच पूजनं क्रियते साधो विष्णोरतुलतेजसा व्रतं च स्वजने सार्धं पुत्राप्याव्याप्तिकामया। भूपस्य वचनं श्रुत्वा साधु प्रोवाच सादरं सर्वं कथय मे राजन् करिष्येऽहं तवोदितं ममापि सन्ततिर्नास्ति ह्यो तस्मात् जायते ध्रुवं। ततो निवृत्य वाणिज्यात् सानन्दो गृहमागतः। भार्याय कैदं सर्वं व्रतं सन्ततिदायकं तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् इति लीलावतीं प्राह पत्नीं साधु सत्तमः। एकस्मिन् दिवसे तस्य भार्या लीलावती सती भर्तृयुक्ता नन्दचित्ता भवधर्मपारायणा गर्भिणी सा भवतस्य भार्या सत्य प्रसाद तस्मै मासी वै तस्याः कन्या रत्नमजायत। दिने दिने सा वृद्धे शुक्लपक्षे यथागति नाम्ना कलावती चेति तन्नामकरणं कृतं। ततो लीलावती प्राह स्वामिनं मधुरं च न करोषि किमर्थं वै पुरा संकल्पितव्रतं। साधुर्वाच विवाह समय तस्याः करिष्यामि व्रतं प्रिये इति भार्या समावस्य जगाम नगरं प्रति। ततः कलावती कन्या व वृद्धे पितृवेश्मने दृष्ट्वा कन्यां ततः साधुर्नगरे सखिभिः सह मन्त्रयित्वा दूतं प्रेषयामास। धर्मिता विवाहार्थं च कन्याया वरं श्रेष्ठं
विचारय तेनादित्यस्य दूतो शोकाञ्चनं नगरमिव तस्मादेकवनिपुत्रं समादायागतो हितः दृष्ट्वा तु सुन्दरं बालं वणिपुत्रं गुणान्वितं ज्ञातिभिर्बन्धुवेशार्थं परितुष्टेन चेतसा दत्तवान् साधुपुत्राय कन्यां विधिविधानतः ततो भाग्यवशातेन विस्मृतं व्रतमुक्तं विवाह समय तस्य हस्तरुष्टो भवत् प्रभु तथा कालेन नियतो निजकर्म विशारदवाणिज्यार्थं तथा शीघ्रं जामातृसहितो वनिक रत्नसारपुरे रम्य गत्वा सिन्धु समीपतः वाणिज्यं करोत् साधुर्जामात्रा श्रीमता सह तो गतो नगरे रम्य चन्द्रकेतुन्द्रिपस्य च एतस्मिन्नेव काले तु सत्यनारायण प्रभु भ्रष्ट प्रतिज्ञाम् आलोक्य शापं तस्मै प्रदत्तवान् दारुणं कठिनं चास्य महादुःखं भविष्यति एकस्मिन् दिवसे राज्ञो धन्मादाय तस्करः तत्रैव चागतो चोरो वणिजो यत्र संस्थितो तत्पश्चात् धावकान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव स तु शीघ्रम् अगच्छितः ततो दूताः समायाता यत्रास्ते सज्जनो वलिक दृष्ट्वा निपधनं तत्र बद्ध्वानितो वनिसुतो हर्षेण धावमानस्य प्रोचो निप समीपतः तस्करो दो समानितो विलोक्या ज्ञापय प्रभु राज्ञा ज्ञप्तास्ततः शीघ्रं दृष्ट्वा मत्ता तुता विभो स्थापितो दो महादुर्गे कारागारे विचारतः माया सत्यदेवस्य न श्रुतं कैस्तयोर्वचः ततस्तयोर्धनं राज्ञा गृहीतं चन्द्रकेतुना तच्छापाच तयोर्गेहे भार्या चैवाति दुःखिता नन्द चौरेणापहृतं सर्वं गृहे अच्युतं धनम् आदि व्याधि समायुक्ता अच्युत्वे पाशा दुःखिता अन्न चिंता परा भूत्वा बभ्राम च गृहे गृहे कलावती तु कन्यापि बभ्राम प्रतिवासरम् एकस्मिन् दिवसे याता क्षुधार्ता द्विजमन्दिरं गत्वा पचव्रतं तत्र सत्यनारायणश्च उपविश्य कथां श्रुत्वा वरं प्रार्थितवत्यपि प्रसादभक्षणं कृत्वा ययो रात्रौ गृहं प्रति माता कलावती कन्यां कथयामास प्रेमतः पुत्री रात्रौ स्थिता कुत्र किं ते मनसि वर्तते कन्या कलावती प्राह मातरं प्रति सत्वरं द्विजालय व्रतं मातर्दृष्टिवाञ्छितसिद्धिदं तच्छ्रुत्वा कन्या का वाक्यं व्रतं कर्तुं समुदिता सा मुदा तु वनिभार्याः सत्यनारायणस्य च व्रतं चक्रे सैव साध्वी बन्धुभिः सह भर्तृजामातो क्षिप्रमागच्छेतां स्वमात्रम् अपराधं च मे भर्तुर्जामातो क्षन्तुमर्हसि हि व्रतेनानेन तुष्टो सत्यनारायण पुनः दर्शयामास स्वप्नं हि चन्द्रकेतुन्द्रिपोक्तं मम बन्धितो मोचे प्रातर्वणिजो नृपसत्तमं देयं धनं च तत्सर्वं गृहीतं यत्त्वयाधुना नो चेत् त्वं न सहिष्यामि स राज्यधनपुत्रकम् एवमाभास्य राजानं ध्यानगम्यो भवत्प्रभो ततः प्रभातसमये च राजा च स्वजनेषु उपविश्य सभामध्ये प्राह स्वप्नं जनं प्रति बद्धो महाजनो शीघ्रं मोचेदो वनिष्ठो इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनो समानीय नृपस्याग्रे प्राहुस्ते विनयान्वितः आनीतो दो वनिपुत्रो मुक्तो निगडबन्धनात् ततो महाजनो चन्द्रकेतु नृपोक्तं अस्मरन्तो पूर्ववृत्तान्तो नो चतुर्यवेगलो राजा वणिसुतो वीक्षय वचः सुप्रोवाच सादरं देवात् प्राप्तं महद्दुःखमिदानीं नास्ति वै वयम् तदा निगडे सन्ताग्य शौरकर्माद्य कार्यत वस्त्रालङ्कारकं दत्त्वा परितोष्य नृपस्यतो पुरस्कृत्य वणिपुत्रो वचसा तोषयद्भृशं पुराणितं तु यद्द्रव्यं द्विगुणे कृत्य दत्तवान् प्रोवाच ततो राजा गच्छ साधु निजाश्रमं राजानं प्रणिपत्याः गन्तव्यं तत्प्रसादतः इत्युक्त्वा तो महावैश्यो जग्मो स्वगृहं प्रति ओम श्री इति श्री स्कंद पुराणे रीवाखंडे श्री सत्यनारायण कथायां तृतीयोऽध्यायः। बोलिए प्रेम से वृंदावन बिहारी लाल की जय, श्री सत्यनारायण भगवान की जय। चतुर्थ अध्याय के लिए फूल ले लेंगे। अथ चतुर्थो अध्याय। सूत उवाच यात्रां तु कृतवान् साधुर्मङ्गलयान पूर्विकां ब्राह्मणेभ्यो धनं दत्त्वा तथा तु नगरमिव कियद्दूरे गते साधु सत्यनारायण प्रभो जिज्ञासां कृतवान् साधो किमस्ति तव नोचितं ततो महाजन्मो मत्तो हेलया च प्रहस्य वै कथं पृच्छसे भो दण्डेन मुद्रां नेतु किमिच्छसे लत्तापत्रादिकं चैव वर्तते तरुणो मम निष्ठुरं च वचः श्रुत्वा सत्यं भवतु ते वचः एवम् उक्त्वा गतः शीघ्रं दण्डितस्य समीपतः कियद्दूरे ततो गत्वा स्थितः सिन्धुः समीपतः गते दण्डेन साधुश्च कृत्य नित्या क्रियतदा नूतीनां तरणीं दृष्ट्वा विस्मयं परमं ययो दृष्ट्वा लतादिकं चैव मूर्छितो न्यपतद्भुवि लब्धसंज्ञो वनिपुत्रः चिन्तान्वितो भवतः तदा तु दोहितो कान्तो वचनं चेदमवृतः किमर्थं क्रियते शोकः शापो दत्तस्य दण्डिना सक्ते तेने सर्वं हि कर्तुं चात्र न संशयः ततस्तक्षरणं यामो वाञ्छितार्थो भविष्यति जामोतर्वचनं श्रुत्वा तत्सकाशं गतस्तदा दृष्ट्वा च दण्डिनं भक्त्या नत्वा प्रोवाच सादरं क्षमस्व चापराधं मे यदुक्तवतो सन्निधो एवं पुनः पुनः
दत्त्वा महाशोकाकुलो भवतः प्रोवाच वचनं धन्यं बिलपन्तं बिलोके च मारुते शृणु मदवाक्यं मम पूजा बहिर्मुख ममाज्ञा च दुर्बुद्धिर्लब्धं दुःखं मुहुर्मुहुः तच्छ्रुत्वा भगवाक्तव्यं स्तुतिं कर्तुं समुदितः साधुर्वाच त्वं माया मोहिता सर्वे ब्रह्माद्या त्रिदुवगतः न जानन्ति गुणान् रूपं तवाश्चर्यमिदं ब्रह्म मूढोऽहं त्वं कथं जाने मोहितः स्वं माया प्रसिद्धं पूजयिष्यामि यथा विभो विस्तरेः पुरावित्तं च तत्सर्वं त्राहि मां शरणागतं श्रुत्वा भक्तियुक्तं वाक्यं परितुष्टो जनार्दनः वरं च वाञ्छितं दत्त्वा तत्रैवान्तर् तथेहरि ततो नावं समारुह्य दृष्ट्वा वित्तप्रपूरितम् कृपया सत्यदेवस्य सफलं वाञ्छितं मम इत्युक्त्वा स्वजने सार्धं पूजां कृत्वा यथा विधेः हर्षेण धाचा भवत्पूर्ण सत्यदेव प्रसादतः नावं सञ्जोय यत्नेन स्वदेशं गमनं कृतं साधुर्जामातरं प्राह पश्य रत्नपुरीं मम दूतं च प्रेषयामास निजवित्तस्य रक्षकं ततो नगरं गत्वा साधु भार्यां विलोके च प्रोवाच वाञ्छितं वाक्यं नत्वा बद्धाञ्जलिः तदा निकटे नगरस्य वचामात्रा सहितो वनिक नागतो बन्धुर्भिश्च वित्ते च बहुभिर्युतः श्रुत्वा दूतमुखाद् वाक्यं महाहर्षवती सती सत्य पूजां तथा कृत्वा प्रोवाच तनुजां प्रति व्रजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मात्रे वचा श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गता सापि पतिं प्रति तेन रुष्ट सत्यदेवो भर्तारं तरणीं तदा संगृह्य च धने साधनं जले तस्यावमज्येत ततः कलावती कन्या न विलोक्य निजं पतिम् अशोकेन महता तत्र रुदन्ति चापतद्भुवे दृष्ट्वा तथा विधां नावं कन्यां स बहु दुःखितामभीतेन मनसा साधु किमाश्चर्यमिदं भवेत् चिन्त्यामास ते सर्वे बभूवस्तवहारिकाः तो लीलावती कन्यां दृष्ट्वा सा विवला भवत् वीरलापाते लोकेन भर्तारं चेदमभृतवेत इदानीं नौकया सार्धं कथं सोऽभूत् लक्षितः न जाने कस्य देवस्य हेलया चैव साहिताः सत्यदेवस्य माहात्म्यं ज्ञातुं वा केन शक्यैः इत्युक्त्वा वीरलापैव ततः च स्वजने सह ततो लीलावती कन्यां क्रोडे कृत्वा रुदतः ततः कलावती कन्या नष्टे स्वामिने दुःखिता गृहीत्वा पादुके तस्यानुगन्तु च मनोदधे कन्या चरितं दृष्ट्वा स भार्या सज्जनो वनिका अतिशोकेन सन्तच्य चिन्त्यामास धर्मितः हितं वा सत्यदेवेन भ्रान्तोऽहं सत्यमाया सत्यपूजां करिष्यामि यथा विभव विस्तरे इति सर्वान् समाहूय कथयित्वा मनोरथम् नत्वा च दण्डवत् भूमौ सत्यदेवं पुनः पुनः ततस्तुष्टो सत्यदेवो दीनानां परिपालकः जगाद वचनं चैनं कृपया भक्तवत्सलः त्यक्त्वा प्रसादं ते कन्यां पतिं द्रष्टुं समागताः यतो दृष्टो भवत् तस्याः कन्याकायाः पतिध्रुवम् गृहं गत्वा प्रसादं च भुक्त्वा सायाति चेत् पुनः लब्धभर्ति सुता साधो भविष्यति न संशयः कन्याका तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं तदा गृहं गत्वा प्रसादं च बुभुज सा पश्चात् स पुनरागत्य ददर्शो स्वजनं पते ततः कलावती कन्यां जगाद पितरं प्रति इदानीं च गृहं याहि विलम्बं कुरुषे कथं तच्छ्रुत्वा कन्याका वाक्यं असन्तुष्टो भूतवनिसुतः पूजनं सत्यदेवस्य कृत्वा विधि विधानतः धनिर्बन्धुगणैः सार्धं जगाम निजमन्दिरं पौर्ण्यामास्यं च संक्रान्तो कृतवान् सत्यस्य पूजनम् इह लोके सुखं भुक्त्वा चान्ते सत्यपूरमेयो इति श्रीस्कन्दपुराणे रेवाखण्डे श्री सत्यनारायण कथायां चतुर्थो अध्यायः। होली वृंदावन बिहारी लाल की जय। श्री सत्यनारायण भगवान की जय। पंचम अध्याय के लिए पुष्प ले लेंगे। अथ पंचमो अध्यायः। साधुसूत उवाच अथान्यच्च प्रवक्ष्यामि शृणुध्वं मुनिसत्तमाः आसीत् तुङ्गध्वजो राजा प्रजापालन तत्परः प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमवापसः एकदा सवनं गत्वा हत्वा भूविधानपशुम् आगत्य वटमूलं च दृष्ट्वा सत्यस्य पूजनं गोपाः कुर्वन्ति सन्तुष्टा भक्तियुक्ताः सबान्धवाः राजा दृष्ट्वा तु दर्पेण न गतो न नाम सः ततो गोपगणाः सर्वे प्रसादं नृपसन्निधौ संस्थाप्य पुनरागत्य च भुक्त्वा सर्वे यथेप्सितं ततः प्रसादं सन्त्यज्य राजा दुःखमवापसः तस्य पुरुषस्थनं नष्टं धनधान्यादिकं च यत् सत्यदेवेन तत्सर्वं नाशितं मनिषितं यतस्तत्रैव गच्छामि यत्र देवस्य पूजनं मनसा तु विनिश्चित्य यो गोपालसन्निधौ ततो सत्यदेवस्य पूजां गोपगणैः सह भक्तिश्रद्धान्वितो भूत्वा चकार विधिना नृपः सत्यदेव प्रसादेन धनपुत्रान्वितो भवत् इह लोके सुखं भुक्त्वा चान्ते सत्यपूरमेयो य इदं कुरुते सत्यव्रतं परं दुर्लभं शृणोति च कथां पुण्यां भक्तियुक्ता फलप्रदां धनधान्यादिकं तस्य भवेत् सत्यप्रसादतः दरिद्रो लभते वित्तं बद्ध्यो मुच्येत बन्धनात् भीतो भयात् प्रमोच्येत सत्यमेवं न संशयः ईप्सितं च फलं भूत्वा चान्ते सत्यपूरं विरजेत इति वाक्यं विप्राक् सत्यनारायण व्रतं यत् कृत्वा सुरदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्यपूजा फलप्रदा केचित् कालं वदिष्यन्ति सत्यमीशं तमिव च सत्यनारायणं केचित् सत्यदेवं तथा परे नानारूपधरो भूत्वा सर्वेषाम् ईप्सितप्रदम्
भविष्यते फलो सत्यव्रत रूपी सनातन श्री विष्णुनाधृतं रूपं सर्वेषां चित्तप्रदं इदं पठते नित्यं शृणोति मुनिसत्तमाः तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः व्रतं यतो कृतं पूर्वं सत्यनारायणस्य च तेषां तत्परजन्मानि कथयामि मुनीश्वरः सतानन्दो महाप्राज्ञः सुदामा ब्रह्मणो ह्यभूत तस्मिन् जन्मनि श्रीकृष्णं ध्यात्वा मोक्षमवापः काष्ठभारो बहो भिल्लोको राजो बभूवः तस्मिन् जन्मनि श्रीराम्यं सेव्यं मोक्षं जगामः उल्कामुखो महाराजो नृपो दशरथो भवत् श्रीरङ्गनाथं सम्पूज्य श्रीवैकुण्ठं तथागतं धार्मिक सत्यसन्धस्य साधुर्मोदध्वजो भवत् देहार्थं क्रकये छित्त्वा दत्त्वा मोक्षम् अवापः तुङ्गध्वजो महाराज स्वयंभुव भवत् किल सर्वान् भागवतान् कृत्वा श्रीवैकुण्ठं तथागतं भूत्वा गोपाश्चते सर्वे व्रजमण्डलवासिनः निहत्य राक्षसान् सर्वान् गोलोकं तु तदायुः निधि श्रीस्कन्दपुराणे रीवाखण्डे श्री सत्यनारायण कथायां पंचमो अध्यायः। बोलिए प्रेम से वृंदावन बिहारी लाल की जय, श्री सत्यनारायण भगवान की जय। उसमें थोड़ा सा कपूर दे करके अग्नि कर दीजिए।